जयति पराशरसूनुः सत्यवती हृदयनन्दनो व्यासः यस्यास्य कमलगलितं वाङ्मयममृतं जगत्पिबति। इदानीम् अत्र वयं यस्य अध्यायस्य पठनं कुर्वन्तः स्मः तस्य अन्ते स्मः वस्तुतः। एकः श्लोकः त्यक्तः आसीत्। त्यक्तः इत्युक्ते अवशिष्टः आसीत्। एकः श्लोकः अवशिष्टः आसीत्। तत्र इदानीं प्रसङ्गः अयमस्ति, नारदः अश्वपतिं वदति, भवतः पुत्र्याः विवाहं तेन सह एव कारयतु, यतोहि सः तु सत्यवान् इत्यादि तत्र ये गुणाः उक्ताः तैः गुणैः युक्तः अस्ति, तेन कारणेन तेन सह एव तस्य विवाहं कारयतु इति। अपि च यद्यपि सः अल्पायुः तथापि इदानीम् इतोपि एकं वर्षमेव तस्य आयुः अस्ति, अवशिष्टमस्ति, इतोपि एकं वर्षमेव सः जीवति। तथापि इदानीं भवतः पुत्री निश्चयं कृतवती अस्ति स एव परिणेतव्यः इति, अतः तेन सह एव भवतः पुत्र्याः विवाहं निर्वर्तयतु इति अश्वपतिमपि उक्त्वा नारदः ततः अन्तर्हितः। अस्तु इति अश्वपतिरपि अङ्गीकरोति। ततः परम् अत्र उच्यते, एवमुक्त्वा समुत्पत्य नारदस्त्रिदिवं गतः राजा विदुहितुः सज्जं वैवाहिकमकारयत्। एवम् उक्त्वा समुत्पत्य नारदः त्रिदिवं गतः। समुत्पत्य इत्युक्ते उत्पतनम् इत्युक्ते कूर्दनम् इत्यर्थः, जम् इति। अत्र तु समुत्पत्य इत्युक्ते आकाशं प्रति समुत्पत्य इति। इत्युक्ते सामान्यतः वयं कोऽपि देवः कथम् अदृश्यः भवति इति वयम् एतत् पश्यामः खलु। तत्र सः एवम् उपरि गच्छति, आकाशं गच्छति, तत्र अन्तर्हितः भवति इति। अत्र एतादृशमेव अस्माभिः मनसि आनेतव्यम्। एवञ्च सः समुत्पत्य इत्युक्ते भूमेः तत्र ऊर्ध्वमुखं गत्वा त्रिदिवं गतः। त्रिदिवम् इत्युक्ते स्वर्गं गतः, त्रिदिवः इत्युक्ते स्वर्गः, तं त्रिदिवं गतः। राजापि दुहितुः सज्जं वैवाहिकम् अकारयत्। राजा अपि वैवाहिकं सज्जम् अकारयत्, दुहितुः वैवाहिकं सज्जम् अकारयत्। सज्जम् इत्युक्ते तत्र सिद्धता इत्यर्थः। सज्जः, सज्जः इति शब्दः, सज्जः सिद्धता। वैवाहिकं सज्जम् अकारयत् इत्युक्ते वैवाहिकीं सिद्धताम् इत्युक्ते विवाहसम्बद्धां सिद्धतां, विवाहसम्बद्धं सज्जम् अकारयत्, कारितवान् इति। अत्र एषः अध्यायः समाप्यते। अग्रिमध्याये एतस्याः कथायाः अनुवर्तनं भवति। मार्कण्डेय उवाच अथ कन्या प्रदाने स तमेवार्थं विचिन्तयन् समानिन्ये च तत्सर्वं भाण्डं वैवाहिकं नृपः। अथ कन्याप्रदाने सः तमेव अर्थं विचिन्तयन्। महोदय, गतवासरे वयं 25 श्लोकानि एव पठितवन्तः खलु? एवं वा? एकक्षणं। 25 No, 30 till 32, 23. No, we went up to 32 only. Yeah, 23 श्लोकः पर्यन्तं समाप्तं. Yeah. Somehow I missed it. I think we are one of us are getting confused. Okay. Astu Mahodaya. We have done. Yeah, astu. स्पष्टमेव खलु? स्पष्टमेव. अस्तु। अहम् अद्य एकवारम् एवं दृष्टवान्, तत्र कियत्पर्यन्तं जातम् इति। ममापि किञ्चित् भ्रमः आसीत्, किन्तु 32 पर्यन्तम् इति अन्ततो गत्वा अहम् एवं चिन्तितवान्।
एवञ्च अथ कन्याप्रदाने सः तमेवार्थं विचिन्तयन् समानिन्ये च तत्सर्वं भाण्डं वैवाहिकं नृपः सः नृपः तमेव अर्थं विचिन्तयन् तमेव अर्थम् इत्युक्ते नारदेन उक्तम् अर्थम् इत्युक्ते नारदेन उक्तं विषयम् अत्र अर्थः इति विषयः इत्यर्थः नारदेन उक्तं विषयं तमेव अर्थं विचिन्तयन् कन्याप्रदाने कस्मिन् विषये इत्युक्ते कन्याप्रदानविषये इत्युक्ते तस्मै एव कन्या प्रदीयताम् इति नारदेन यदुक्तं तमेव अर्थं तमेव विषयं विचिन्तयन् तत् सर्वं वैवाहिकं भाण्डं समानिन्ये वैवाहिकं भाण्डम् इत्युक्ते अत्र व्याख्याने उक्तमस्ति वैवाहिकी तत् विवाहसम्बद्धा सामग्री इति विवाहसम्बद्धा या सामग्री अस्ति विवाहसामग्री या अस्ति सा सामग्री एव वैवाहिकं भाण्डम् इति अत्र उक्तम् एवञ्च तादृशं वैवाहिकं भाण्डं सः समानिन्ये इत्युक्ते सर्वम् आनीय एकत्रीकृतवान् इति तत्र समानिन्ये इति लिट्लकाररूपम् एतत् ज्ञायते खलु तत्र समानिन्ये समानिन्याते समानिन्यिरे इत्येवं रीत्या रूपाणि भवन्ति समानयते इति क्रियापदम् यतोहि वस्तुतः समानयति इति प्रयोगः प्रसिद्धः लोके अत्र तु तार्शप्रयोगः इति वक्तव्यं समानिन्ये इति कर्मणि प्रयोगः तु भवति इत्युक्ते समानीयते इत्यस्य समानिन्ये इति रूपं भवति किन्तु अत्र तु कर्मणि रूपम् इति स्वीकर्तुं न शक्यते यतोहि नृपः समानिन्ये इत्यस्ति नृपः वैवाहिकं भाण्डं समानिन्ये नीन् प्रापणे उभयपदी वा सत्यं सः धातुः उभयपदी एव अस्ति सो निन्ये लिट् आत्मनेपदी रूपं वा सत्यम् आत्मनेपदी रूपम् इत्युक्ते समानयते इति लट्लकारे रूपं भवति समानयते तस्य लिट्लकारे एकवचने समानिन्ये इति भवति किन्तु सामान्यतः लोके तत्र समानयते इति आत्मनेपदिनः प्रयोगः न क्रियते सामान्यतः परस्मैपदिनः समानयति इत्येव प्रयोगः लोके क्रियते किन्तु अत्र आत्मनेपदी प्रयोगः कृतः अस्ति तत्र परस्मैपदीरूपं चेत् समानिनाय इति वक्तव्यं निनाय इति परस्मैपदीरूपं निन्ये इति आत्मनेपदीरूपम् महोदय नी धातोः लिट् लकारे नेये इति अस्ति ततः कथं निन्ये इति भवति किमित्यस्ति नी धातोः नय धातोः नेये इति अस्ति नयति नेये इति अस्ति लिट् लकारे तस्य नेये नेयाते नेयिरे इति अस्ति किन्तु तस्य नयति इत्यस्य एव वा आम् नयते इत्यस्य अच्छा नयते इत्यस्य नेये इत्यस्ति वा तत्र नेये नेयाते नेयिरे इति अस्ति तस्य किन्तु परस्मैपदीरूपं किमस्ति लिट्लकारे अत्र आत्मनेपदीरूपमेव अस्ति अष्टाध्यायी.com तः पश्यामि आत्मनेपदी इति अस्ति नय धातुः तद् भिन्नं तद्भिन्नं धातुरेव भिन्नः तत्र धातुः कः दत्तः तत्र धातोः स्वरूपं किम् नय इति अस्ति तद्भिन्नमेव तद्भिन्नं वा क्षम्यताम् किन्तु यदि भवत्याः समीपे तत् पुस्तकमस्ति तर्हि णीन् प्रापणे धातोः एकवारं पश्यतु इदानीमेव वयं
तत् कन्फर्म् कुर्मः। नी इति भवादिगणे पश्यतु भगिनी सुमति भगिनी। सत्यं अस्तु। भवादिगणे भवति, भवादिगणे भवति। वादिगणे। अस्तु, धन्यवादः। नीं प्रापणे इति धातुः। Just going forward, let us save all the questions to the end so that Yeah. the flow is not disturbed. अस्तु, क्षम्यताम्। Okay. समानिन्ये च तत्सर्वं भाण्डं वैवाहिकं नृपः। एवञ्च तत्सर्वमपि सः एकत्र समानीतवान् इति तात्पर्यम्। इत्युक्ते विवाहसामग्रीं सर्वाम् एकत्र सः सङ्गृहीतवान् इति। अग्रे ततो वृद्धान् द्विजान् सर्वान् ऋत्विजः सपुरोहितान् समाहूय दिने पुण्ये प्रययौ सह कन्यया। ततः वृद्धान्, वृद्धाः इत्युक्ते तत्र वयोवृद्धाः इति स्वीकर्तुं शक्यते। द्विजान्, द्विजाः इत्युक्ते वस्तुतः अत्र सामान्यतः द्विजशब्दः ब्राह्मणान् उद्दिश्य एव प्रयुज्यते, अतः द्विजान् इत्युक्ते ब्राह्मणान् इत्यर्थः। तथैव सर्वान् ऋत्विजः, ऋत्विजः इत्युक्ते ऋत्विक् इत्युक्ते यागे यः पुरोहितः भवति सः ऋत्विक् इति उच्यते। इत्युक्ते यः यागं कारयति, यः यज्ञं कारयति सः ऋत्विक्। ऋत्विज् इति जकारान्तं प्रातिपदिकमत्र, यथा वणिज् इति तथैव ऋत्विज् इति प्रातिपदिकं। ऋत्विक्, ऋत्विजौ, ऋत्विजः इत्येवं रूपाणि। अत्र तु सर्वान् ऋत्विजः, ऋत्विजः इति अत्र द्वितीया विभक्तौ बहुवचने। एवञ्च सर्वान् ऋत्विजः इत्युक्ते सर्वान् ऋत्विग्जनान् सपुरोहितान्। पुरोहिताः इत्युक्ते अन्ये, इत्युक्ते अन्येषु कार्येषु ये तानि कार्याणि ये कारयन्ति ते पुरोहिताः। वस्तुतः ऋत्विजः अपि पुरोहिताः एव, किन्तु यागे पौरोहित्यं ये कुर्वन्ति तेषां कृते विशेषरूपेण एषः शब्दः प्रयुक्तः अस्ति। एवञ्च सपुरोहितान् ऋत्विजः सर्वान् अपि समाहूय दिने पुण्ये, पुण्ये दिने कन्यया सह प्रययौ, कन्यया सह पुत्र्या सह प्रययौ। प्रयाति इत्युक्ते प्रयाणं करोति इति, प्रययौ इत्युक्ते प्रयाणं कृतवान् इति। याति, यातः, यान्ति इति यत् क्रियापदं प्रसिद्धं क्रियापदमस्ति तस्यैव लिट्लकाररूपं। प्र इति उपसर्गः, प्रयाति तस्य प्रययौ, प्रययौ, प्रययतुः, प्रययुः। समाहूय दिने पुण्ये प्रययौ सह कन्यया मेध्यारण्यं सगत्वा च द्युमत्सेनाश्रमं नृपः पद्भ्यामेव द्विजैः सार्धं राजर्षिं तमुपागमत्। मेध्यारण्यं सह गत्वा, सह मेध्यारण्यं गत्वा, मेध्यम् इत्युक्ते पवित्रम् इति। मेध्यम् अमेध्यम् इति पदं तु श्रुतं स्यात्। मेध्यं पवित्रम्, अमेध्यम् इत्युक्ते अपवित्रम् इति। एवञ्च मेध्यारण्यं, मेध्यम् अरण्यं सह गत्वा द्युमत्सेनाश्रमं नृपः, तत्र द्युमत्सेनस्य आश्रमं गत्वा पद्भ्यामेव द्विजैः सार्धं राजर्षिं तम् उपागमत्। तस्य राजर्षेः इत्युक्ते द्युमत्सेनस्य, अत्र द्युमत्सेनः एव राजर्षिः इदानीम्, इत्युक्ते सत्यवतः पिता। द्युमत्सेनं, राजर्षिं द्युमत्सेनं पद्भ्यामेव उपागमत्। पद्भ्यामेव इत्युक्ते तत्र एषः तु अश्वपतिः राजा इति कारणेन सः रथेन गच्छति, किन्तु रथं तत्र संस्थाप्य एकत्र तस्य आश्रमपर्यन्तं पद्भ्यामेव गतवान्। इत्युक्ते रथेन गतं चेत् तत्र कोलाहलः भवति इति कृत्वा पादाभ्यामेव गतवान्। द्विजैः सार्धम्, अन्यैः ब्राह्मणैः सह गतवान्। राजर्षिं तम् उपागमत्, उपागमत् इत्युक्ते उपगतवान् इति। उपगच्छति इत्यस्य लुङ्लकारः, उपागमत्, उपागमताम्, उपागमन् इति। लङ्लकारः न लुङ्लकारः। लङ्लकारे चेत्
उपागच्छत् इति स्यात्। अत्र तु उपागमत् इत्यस्ति लुङ्लकारः इत्युक्ते समीपं गतवान् इति अर्थः। अनन्तरं तत्र अपश्यन् महाभागं शालवृक्षमुपाश्रितं कौश्यां दृश्यां समासीनं चक्षुर्हीनं नृपं तदा। तत्र सः अपश्यत्, तत्र सः दृष्टवान्। कं दृष्टवान्? महाभागम्। एतत् सर्वम् अग्रे नृपम् इत्यस्य विशेषणं। यः द्युमत्सेनः तत्र अस्ति, द्युमत्सेनः इदानीं नेत्रहीनः अस्ति, अतः एव तं महाभागं शालवृक्षमुपाश्रितं, सः शालवृक्षम् उपाश्रित्य उपविष्टवान् आसीत्। शालवृक्षः इति कश्चन वृक्षविशेषः। तं वृक्षम् उपाश्रित्य इत्युक्ते किम्? तस्य वृक्षस्य अधः इति तात्पर्यम्। कौश्यां वृस्यां, वृसि इति तत्र उपवेष्टुं यत्र वयम् उपविशामः तत् कटः इति वयं वदामः खलु, तादृशम्। किन्तु तत् केन निर्मितं? कुशेन निर्मितं। कुशः इत्युक्ते दर्भः, तेन दर्भैः निर्मितं, कुशैः निर्मितम्, अतः कौशी। तत्र वृसि इति शब्दस्य कटः इत्यर्थः, इत्युक्ते यत्र वयम् उपविशामः सा भवति वृसि। सा वृसि कीदृशी? वृसि तु तत्र येन केनापि निर्मिता स्यात्, किन्तु अत्र केन निर्मिता इत्युक्ते कुशैः निर्मिता। तेन कारणेन सा वृसि कौशी अस्ति। कुशस्य विकारः कौशः अथवा कौशी। पुंलिङ्गे चेत् कौशः, स्त्रीलिङ्गे चेत् कौशी इति। एवञ्च कौश्यां वृस्यां समासीनं, समासीनः इत्युक्ते उपविष्टः, तथा उपविष्टं चक्षुर्हीनं नृपं दृष्टवान्। चक्षुर्हीनं, चक्षुषा हीनं चक्षुर्हीनम् इत्युक्ते सः नेत्रहीनः आसीत्, चक्षुर्हीनः आसीत्। तत्र चक्षुस् शब्दः सकारान्तशब्दः इति कारणेन तत्र चक्षुर्हीनम् इति रेफोऽपि तत्र आवश्यकः। केवलं चक्षुहीनम् इति न वक्तव्यं, चक्षुर्हीनम्। एवञ्च चक्षुर्हीनं तं नृपम् अपश्यत्। स राजा तस्य राजर्षेः कृत्वा पूजां यथार्हतः वाचा सुनियतो भूत्वा चकारात्मनिवेदनम्। सः राजा तस्य राजर्षेः यथार्हतः पूजां कृत्वा, यथा अर्हतः तस्य राजर्षेः पूजां कृत्वा तत्र अर्हन् इति शब्दः, अत्र अर्हतः इति सत्यम्। अर्हन्, अर्हत् इति तकारान्तशब्दः। अर्हन्, अर्हन्तौ, अर्हन्तः इत्युक्ते यः अर्हति सः अर्हन् इत्युक्ते अत्र पूज्यः इति अर्थः। तत्र अर्हः इति अर्हपूजायाम् इति। तत्र अर्हण इति शब्दस्यापि पूजा इत्यर्थः अस्ति, अर्ह इति शब्दस्यापि पूजा इत्यर्थः अस्ति। अतः अर्हन् इति शब्दस्य यः पूज्यः सः अर्हन् इति। एवञ्च अर्हतः तस्य राजर्षेः पूजां कृत्वा सः वाचा सुनियतो भूत्वा, वाचा सुनियतः इत्युक्ते वाग्विषये सुनियतः, वाग्विषये निग्रहवान् भूत्वा इत्युक्ते वाचः विषये निग्रहम् आनीय चकार आत्मनिवेदनं, स्वस्य निवेदनं चकार।
तस्यार्घ्यमासनं चैव गां चावेद्य स धर्मवित् किमागमनमित्येवं राजा राजानमब्रवीत्। तस्य अर्घ्यम् आसनं चैव गां च आवेद्य सः धर्मवित् सः धर्मवेत्ता तस्य अर्घ्यं तथैव आसनम् अत्र षोडशोपचारपूजासु एतत् सर्वम् अन्तर्भवति। अर्घ्यं पाद्यम् आचमनीयम् आसनं वस्त्रम् इत्यादि इत्यादि एतत् सर्वमपि आसनं चैव गां च आवेद्य गाम् इत्युक्ते तत्र गौः इत्येव अन्यः कोऽपि अर्थः अस्ति वा इति दृष्टवान् किन्तु गौः इत्येव धेनुः तत्सर्वम् आवेद्य आवेद्य इत्युक्ते तत्सर्वं दत्त्वा सः धर्मवित् किमागमनमित्येवं राजा राजानमब्रवीत्। राजा राजानमब्रवीत् इत्युक्ते राजा द्युमत्सेनः राजानम् अश्वपतिम् अब्रवीत् किमागमनम् इत्येवम् अब्रवीत्। किमागमनस्य कारणं केन कारणेन आगमनं जातम् इति अब्रवीत् इति उक्तवान् इत्युक्ते एवं प्रश्नं पृष्टवान् इति। तदा तस्य सर्वमभिप्रायम् इति कर्तव्यताञ्च ताम् सत्यवन्तं समुद्दिश्य सर्वमेव न्यवेदयत्। तस्य सर्वम् अभिप्रायम् इति कर्तव्यताञ्च तत्र तस्य सर्वम् अभिप्रायम् इत्युक्ते सत्यवतः अभिप्रायम् इति तात्पर्यम्। अत्र तस्य सर्वम् अभिप्रायम् इत्युक्ते अश्वपतेः अभिप्रायः एव। अश्वपतिः स्वीयम् अभिप्रायं वदन्नस्ति सम्यक्। अतः तस्य अभिप्रायम् इत्युक्ते तत्र तस्य अश्वपतेः इत्येव स्वीयं सर्वम् अभिप्रायं तथैव इति कर्तव्यताम्। इति कर्तव्यता इत्युक्ते इदानीं किं किं करणीयमस्ति आदौ किमर्थम् आगतम् इत्युक्ते भवतः पुत्रस्य सत्यवतः अपेक्षया अहम् आगतवान् मम पुत्र्याः तेन सह विवाहं कारयितुम् इच्छामि इति एतं विषयं स्वीयम् एतम् अभिप्रायम् उक्त्वा तथैव इति कर्तव्यतामपि उक्त्वा इत्युक्ते इति कर्तव्यता इत्युक्ते एवं कर्तुं शक्नुमः एवं कर्तुम् इच्छामः इत्येतदपि उक्त्वा सत्यवन्तं समुद्दिश्य सर्वमेव न्यवेदयत्। सत्यवन्तम् उद्दिश्य इत्युक्ते सत्यवतः विषये अत्र सत्यवतः विषये यद्यत् वक्तव्यमस्ति वक्तुमिच्छति तत्सर्वमपि तस्मै न्यवेदयत्। द्युमत्सेनाय न्यवेदयत्। कः? अश्वपतिः। अश्वपतिरुवाच इदानीम् अश्वपतेः वाक्यं किम् इति इदानीम् अत्र इदानीम् अस्मिन् श्लोके किम् उक्तम् अश्वपतिः तं द्युमत्सेनं सर्वं विषयम् अवदत् इति उक्तम्। इदानीम् अश्वपतेः वाक्यं किम् इति साक्षात् अत्र उच्यते। अश्वपतिरुवाच सावित्री नाम राजर्षे कन्येयं मम शोभना तां स्वधर्मेण धर्मज्ञ स्नुषार्थे त्वं गृहाण मे। हे राजर्षे इयं मम कन्या सावित्री नाम शोभना कन्या शोभना इत्यपि विशेषणम्। हे राजर्षे इयं मम शोभना कन्या सावित्री नाम। स्पष्टं खलु? एतत्तु स्पष्टमेव अस्ति। तां स्वधर्मेण धर्मज्ञ स्नुषार्थे त्वं गृहाण मे। हे धर्मज्ञ त्वं एतां स्वधर्मेण स्वधर्मेण इत्युक्ते स्वस्य धर्मेण इत्युक्ते धर्मानुसारं स्नुषार्थे गृहाण। स्नुषार्थे इत्युक्ते भवान् एतां भवतः स्नुषारूपेण स्वीकरोतु। स्नुषा इत्युक्ते पुत्रस्य पत्नी।
स्नुषारूपेण एतां त्वं गृहाण। गृहाण इत्युक्ते गृह्णाति इत्यस्य लोट्लकारे मध्यमपुरुषे एकवचनं। गृह्णातु, गृह्णीतां, गृह्णन्तु, गृहाण इति। एवं गृहाण इति मध्यमपुरुषे एकवचने भवति लोट्लकारे। एवञ्च एतं गृहाण कथं स्नुषारूपेण इत्युक्ते भवतः पुत्रस्य एतया सह विवाहं कारयतु इति। तदा द्युमत्सेनः वदति। अत्र छन्दसः परिवर्तनं जातमस्ति। च्युता स्मराज्याद् वनवासमाश्रिताः चरामधर्मं नियतास्तपस्विनः कथं त्वनर्हा वनवासमाश्रमे निवत्स्यते क्लेशमिमं सुता तव। द्युमत्सेनः पृच्छति। द्युमत्सेनस्य इदानीं चिन्ता भवति। चिन्ता का इत्युक्ते सावित्री कथम् अत्र जीवनं कर्तुं शक्नोति इति। यतोहि सावित्री तु राजकुमारी अस्ति। अत्र कथम् अरण्ये कथं सा जीवितुं शक्नोति इति। तदेव सा वदति। च्युता स्मराज्याद् वनवासमाश्रिताः। वयं राज्यात् च्युताः स्मः। राज्यात् च्युताः इत्युक्ते राज्यम् अपगतम् अस्माकं। राज्यात् भ्रष्टाः स्मः वयं। तेन कारणेन वनवासम् आश्रिताः। इदानीं वनवासं कुर्वन्तः स्मः। चराम धर्मं नियतास्तपस्विनः। नियताः इत्युक्ते निग्रहवन्तः इत्युक्ते नियमं पालयन्तः। वयं धर्मं चरामः, धर्मस्य आचरणं कुर्मः। वयं तपस्विनः इत्युक्ते इदानीं वयं न राजानः, अपि तु वयं तपस्विनः स्मः। कथं तु अनर्हा वनवासमाश्रमे निवत्स्यते क्लेशमिमं सुता तव। एतस्य अनर्हा इत्युक्ते वनवासस्य अनर्हा तव सुता। कथम् आश्रमे, अस्माकम् आश्रमे कथं वनवासं निवत्स्यते। वनवासं निवत्स्यते इत्युक्ते वनवासं करोति इति। अत्र प्रयोगः कीदृशः अस्ति इत्युक्ते वनवासं वसति इति। एतादृशः प्रयोगः बहुत्र भवति। चर्चां चर्चति अथवा चर्चयति इत्यपि। चर्चां चर्चयति, भोजनं भुङ्क्ते, चित्रं चित्रयति इति वदेव अत्र वनवासं वसति इति। वनवासं वसति इत्युक्ते वनवासं करोति इति तात्पर्यम्। अत्र वनवासं निवत्स्यते इति। वसति इत्यस्य भविष्यत्काले वत्स्यति इति भवति। किन्तु अत्र आत्मनेपदिरूपं प्रयुक्तम् अस्ति। वस्तुतः नीत्यस्य नीत्युपसर्गपूर्वकस्य एतस्य धातोः निवसति इति परस्मैपदिरूपमेव भवति, किन्तु अत्र आर्षप्रयोगः इति स्वीकरणीयम्। एतस्मिन् विषये अस्माभिः जागरूकैः भवितव्यम्। अत्र केचन प्रयोगाः आर्षप्रयोगाः सन्ति। अतः अत्र एवं धातोः एतादृशः प्रयोगः अस्ति इति कृत्वा एतत् कर्तुं शक्यते इति अस्माभिः न चिन्तनीयम्। अतः शब्दानां प्रयोगविषये अस्माभिः किञ्चित् शब्दरूपस्य प्रयोगविषये वयं शब्दानां परिचयं प्राप्तुं शक्नुमः। तत्र कस्मिन् अर्थे कः शब्दः प्रयोक्तव्यः एतत् सर्वं वयमत्र ज्ञातुं शक्नुमः। किन्तु शब्दरूपं यदा प्रयोक्तव्यं, विशेषरूपेण क्रियापदरूपं यदा प्रयोक्तव्यं, तदा तु बहवः आर्षप्रयोगाः भवन्ति। अस्तु, एवञ्च भवतः एषा सुता कथं वनवासं निवत्स्यते, कथम् एवं तत्र वासं कर्तुं सा शक्नोति इति पृच्छति। अनन्तरं सुखं च दुःखं च भवात्मकं यदा विजानाति सुताहमेव च। न मद्विधेयुज्यति वाक्यमीदृशं विनिश्चयेनाभिगतोऽस्मि ते नृप। एकक्षणं
तत्र अर्थः कः इति एकवारं पश्यामि। इदानीम् अश्वपतिः इदानीं वदति सुखञ्च दुःखञ्च भवाभवात्मकम्। सुखं दुःखम् इत्येतत् सर्वमपि भवम् अभवम् इति। भवात्मकम् अभवात्मकञ्च। भवम् इत्युक्ते यत् भवति तत् भवम् इत्येवं तत्र पदं स्वीकृतम्। इत्युक्ते यत् उत्पद्यते तत् भवम्, यत् नश्यति तत् अभवम्। एवञ्च सुखं दुःखञ्च तत् भवम् अपि भवति अभवम् अपि भवति। इत्युक्ते उत्पद्यते नश्यति च। तेन कारणेन यदा विजानाति सुताहमेव च, एतत् सर्वम् अहं तथैव मम सुता मम पुत्री इति आवां द्वौ अपि एतत् जानीवः। मम सुता अपि जानाति अहमपि जानामि। यदा विजानाति सुता अहमेव च, सुता विजानाति अहमपि विजानामि एतत्। तेन कारणेनैव न मद्विधे युज्यति वाक्यमीदृशं। युज्यते इति वस्तुतः वक्तव्यम्। इत्युक्ते अस्माकं लौकिकसंस्कृते युज्यते इति भवति, किन्तु अत्र युज्यति इति आर्षप्रयोगः। ईदृशं वाक्यं मद्विधे न युज्यति इत्युक्ते मादृशस्य पुरतः भवता एतादृशं वाक्यं न वक्तव्यम्। इत्युक्ते एतद् वाक्यम् अतीव दीनानां वाक्यमस्ति। द्युमत्सेनेन यद् वाक्यम् उक्तं, वयं तु वनवासिनः, अतः अत्र भवतः पुत्र्याः कष्टं स्यादिति एवं यदुक्तं तेन द्युमत्सेनेन, यतोहि भवान् अपि राजर्षिः अस्ति, अतः भवतः एतादृशानि दीनवचनानि न वक्तव्यानि मम पुरतः। मद्विधे इत्युक्ते मत्सदृशे इत्यर्थः। मद्विधे ईदृशं वाक्यं न युज्यति। विनिश्चयेत् विनिश्चयेनाभिगतोऽस्मि ते नृप। विनिश्चयेन एव इत्युक्ते भवतः पुत्रेण सह मम पुत्र्याः विवाहः कारणीयः इति निश्चयं कृत्वा एव भवन्तम् अभिगतः अस्मि। इत्युक्ते भवतः समीपम् आगतः अस्मि। हे नृप, अहं भवतः समीपम् आगतः अस्मि इति। अनन्तरम् आशां नार्हसि मे हन्तुं सौहृदात् प्रणतस्य च अभितश्चागतं प्रेम्णा प्रत्याख्यातुं न मार्हसि। आशां नार्हसि मे हन्तुं, मे आशां हन्तुं न अर्हसि। मम आशां हन्तुम् इत्युक्ते मां निराशं कर्तुं भवान् न अर्हसि। भवान् न अर्हति इत्युक्ते मां भवान् निराशं मा करोतु इति तात्पर्यम्। इदानीं भवान् मम निवेदनं निराकरोति चेत् मम निराशा भवति, अतः मां भवान् निराशं मा करोतु। नार्हसि इत्युक्ते कृपया मा करोतु इति तात्पर्यम्। किमर्थं? सौहृदात् प्रणतस्य च, प्रणतस्य मम आशां हन्तुं। किमर्थं? सौहृदात्। सौहृदम् इत्युक्ते मित्रत्वम् इत्यर्थः। आवयोर्मध्ये मित्रत्वम् अथवा मैत्री अस्ति इति कारणेन, सौहृदम् अस्ति इति कारणेन प्रणतस्य मम, प्रणतः इत्युक्ते आगत्य प्रार्थनां कुर्वतः मम आशां व्यर्थां कर्तुम्, इत्युक्ते मम आशां निष्फलां कर्तुं त्वं न अर्हसि। इत्युक्ते तथा भवता कृपया न करणीयम्। अभितश्चागतं प्रेम्णा प्रत्याख्यातुं न मार्हसि। प्रेम्णा अभितः आगतं मां प्रत्याख्यातुं न अर्हसि।
प्रत्याख्यातम् इत्युक्ते निराकर्तुं, प्रत्याख्यानम् इत्युक्ते निराकरणम् इति। अभितः आगतम्, अभितः इत्युक्ते अत्र पुरतः इत्यर्थः। भवतः अभितः इति शब्दस्य द्वयोरपि पार्श्वयोः इत्यपि अर्थः अस्ति, तथैव अभितः इति शब्दस्य पुरतः इत्यपि अर्थः अस्ति। माम् अभितः जनाः सन्ति इत्युक्ते मम वामपार्श्वे दक्षिणपार्श्वे च जनाः सन्ति इत्यपि अर्थः भवति, मम पुरतः जनाः सन्ति इत्यपि अर्थः भवति। अतः अत्र अभितः इत्यस्य पुरतः इत्यर्थः। अभितः आगतं कथं प्रेम्णा आगतं मां प्रत्याख्यातुं, मम प्रत्याख्यानं कर्तुं, मम निराकरणं कर्तुं त्वं न अर्हसि, एतद् भवता न कर्तव्यम् इति। अनन्तरम् अनुरूपो हि युक्तश्च त्वं ममाहं तवापि च स्नुषां प्रतीच्छ मे कन्यां भार्यां सत्यवतः सतः। अनुरूपो हि युक्तश्च त्वं ममाहं तवापि च। त्वं मम अनुरूपः तथैव अहं तव अनुरूपः। अनुरूपो हि युक्तश्च, युक्तः इत्युक्ते योग्यः इत्युक्ते अहं भवतः अनुरूपः योग्यश्च अस्मि, तथैव भवान् मम अनुरूपः योग्यश्च अस्ति। अत्र पश्यतु, तत्र तत्र दैन्येन वाक्यं किमपि न वदति सः। दीनानां वचनम् अत्र नास्ति एव। तत्र आदरमपि करोति, तथैव सहजतया वदति। इत्युक्ते भवानेव श्रेष्ठः, अहं नीचः अस्मि इत्येवं भावमपि न प्रकटयति, अथवा अहङ्कारेणापि न वदति। अत्र उभयथापि नास्ति, अहङ्कारेणापि नास्ति, अतिविनयेनापि न, अपि तु मैत्रीभावेन एव अत्र एतानि वाक्यानि वदति। अहं भवतः अनुरूपः योग्यश्च अस्मि, भवान् मम अनुरूपः योग्यश्च अस्ति। इत्युक्ते परस्परम् आवाम् अनुरूपौ स्वः इति तात्पर्यम्। अतः स्नुषां प्रतीच्छ मे कन्यां, प्रतीच्छ इत्युक्ते स्वीकरोतु, प्रतीच्छति, प्रतीति उपसर्गः, इच्छति इति तदेव क्रियापदम्। प्रतीच्छति इत्युक्ते स्वीकरोति इति। मे कन्यां स्नुषारूपेण स्वीकरोतु, सत्यवतः भार्यारूपेण स्वीकरोतु। सतः सत्यवतः, तत्र कीदृशः सत्यवान् इत्युक्ते सन् सत्यवान्। सन् इत्युक्ते सज्जनः, तस्य सतः इत्युक्ते सज्जनस्य सत्यवतः भार्यारूपेण स्वीकरोतु, भवतः स्नुषारूपेण स्वीकरोतु इति वदति। तदा युमत्सेन उवाच पूर्वमेवाभिलषितः सम्बन्धो मे त्वया सह भ्रष्टराज्यस्त्वहमिति तत एतद्विचारितम् अभिप्रायस्त्वयं यो मे पूर्वमेवाभिकाङ्क्षितः स निर्वर्ततु मेऽद्यैव काङ्क्षितो ह्यसि मे तिथिः। सः वदति पूर्वमेव अभिलषितः एषः सम्बन्धः, त्वया सह एतादृशः सम्बन्धः मया पूर्वमेव अभिलषितः, पूर्वमेव अहम् एतं सम्बन्धम् इष्टवान् आसम्। भवतः पुत्रीं मम स्नुषारूपेण आनयेयम् इति अहं पूर्वमेव चिन्तितवान् आसम्, किन्तु भ्रष्टराज्यः, अहं तु भ्रष्टराज्यः इति, भ्रष्टराज्यस्त्वहमिति, अहं तु भ्रष्टराज्यः इति कृत्वा तत एतद्विचारितम्। तत एतद्विचारितम् इत्युक्ते एतत् न भवेत्, एवं भवितुं न शक्येत इति मया विचारितम्, इति मया चिन्तितम्। अभिप्रायस्त्वयं यो मे पूर्वमेवाभिकाङ्क्षितः, अतः भवता इदानीम् उक्तः यः अभिप्रायः अस्ति, सः अभिप्रायः मया पूर्वमेव
अभिकाङ्क्षितः इष्टः अतः स निरुवर्ततु मेऽद्यैव काङ्क्षितोऽस्ति मे तिथिः सः मम अद्यैव निरुवर्ततु सः इत्युक्ते मम अभिप्रायः यः अभिप्रायः पूर्वमेव अभिकाङ्क्षितः आसीत् सः अभिप्रायः भवतः यः अभिप्रायः प्रकटीकृतः सः पूर्वमेव मया काङ्क्षितः आसीत् अतः सः अभिप्रायः सः आशयः इदानीं निरुवर्ततु निरुवर्ततु इत्युक्ते तत् भवतु तत् सम्पद्यताम् इति अत्र निरुवर्ततु इति परस्मैपदीप्रयोगः कृतः वस्तुतः निरुवर्तते इति एतत् आत्मनेपदी क्रियापदमस्ति अतः वस्तुतः अस्माभिः प्रयोगः करणीयः चेत् निरुवर्तताम् इति वक्तव्यम् किन्तु अत्र आर्षप्रयोगः अस्ति निरुवर्ततु इति चिन्ता नास्ति स निरुवर्ततु मेऽद्यैव काङ्क्षितोऽस्ति मे तिथिः अतः त्वं मम काङ्क्षितः अतिथिः असि इत्युक्ते मम इष्टः अतिथिः असि त्वम् इति वदति ततः सर्वान् समानाय्य द्विजान् आश्रमवासिनः यथाविधि समुद्वाहं कारयामास तु नृपौ ततः सर्वान् समानाय्य क्षम्यताम् सर्वानपि आहूय सर्वेषामपि आमन्त्रणं दत्वा तान् आहूय तान् आनाययति इत्यत् क्रियापदमस्ति तस्य आनाय्य इति रूपं भवति आनयति इति न आनाययति इति निजन्तप्रयोगः आनयति इत्यस्य आनीय इति भवति अथवा समानयति इत्यस्य समानीय इति अतः समानाययति लट्लकारे समानाययति इति तत्र या इति वारद्वयं वक्तव्यं समानाययति तस्य ल्यबन्तं रूपं समानाय्य सर्वानपि कान् द्विजान् आश्रमवासिनः सर्वान् द्विजान् समानाय्य सर्वान् आहूय यथाविधि समुद्वाहं कारयामास तु नृपौ समुद्वाहम् इत्युक्ते विवाहं यथाविधि विधिवत् शास्त्रानुसारं कारयामासतुः तौ नृपौ इत्युक्ते सावित्र्याः पिता अश्वपतिः सत्यवतः पिता द्युमत्सेनश्च तौ विवाहं कारयामासतुः कारयति इति यत् क्रियापदमस्ति तस्य कारयामासतुः कारयामासुः इति लिट्लकारे रूपाणि अनन्तरं दत्त्वा सोऽश्वपतिः कन्यां यथार्हं सपरिच्छदं ययौ स्वमेव भवनं युक्तः परमया मुदा एवञ्च कन्यां सः अश्वपतिः कन्यां दत्त्वा तत्र विवाहरूपेण तस्याः विवाहं कृत्वा दत्त्वा यथार्हं सपरिच्छदम् तत्र कन्यादानसमये सपरिच्छदं कन्यां दत्तवान् तत्र परिच्छद् इति शब्दः तत्र सपरिच्छदं कन्यां दत्त्वा इत्यस्ति इत्युक्ते सपरिच्छदम् इति कन्याम् इत्यस्य विशेषणं तर्हि सपरिच्छत् इति कन्या इत्यस्य विशेषणं भवति तत्र परिच्छत् इति शब्दस्य परिवारजनाः इत्यर्थः परिवारजनाः इत्युक्ते सेवकाः सैनिकाः अङ्गरक्षकाः इत्यर्थः तेषां कृते परिच्छत् इति पदम् अत्र दकारान्तं प्रातिपदिकमस्ति परिच्छत् इति प्रथमा विभक्तौ तकारान्तं भवति एवञ्च सपरिच्छदं
कन्यां प्रदाय इत्युक्ते केवलं कन्यां दत्तवान् इति न, कन्यया सह किञ्चित् कन्याशुल्कमपि दत्तवान्। यथार्थम् इत्युक्ते अर्हतानुसारं ययौ स्वमेव भवनं युक्तः परमया मुदा। स्वं भवनं परमया मुदा युक्तः ययौ परमया मुदा अतीव सन्तोषेण अतीव आनन्देन ययौ गतवान्। याति इत्यस्य लिट्लकारः। तत्र परमया मुदा इति मुदा तत्र मुद् इति दकारान्तं प्रातिपदिकं प्रथमविभक्तौ मुत् इति भवति। मुत् मुदौ मुदः स्त्रीलिङ्गशब्दः अस्ति, अतः परमया मुदा इति। अनन्तरं सत्यवानपि तां भार्यां लब्ध्वा सर्वगुणान्वितां मुमुदे सा च तं लब्ध्वा भर्तारं मनसेप्सितं। सत्यवानपि तां भार्यां लब्ध्वा ईदृशीं सर्वगुणान्वितां सर्वैः गुणैः अन्वितां तां भार्यां लब्ध्वा सत्यवानपि मुमुदे, तथैव सा च तं लब्ध्वा भर्तारं तं लब्ध्वा मुमुदे। कीदृशं भर्तारं? मनसा ईप्सितं, मनसा इष्टं, तया मनसा इष्टं तं भर्तारं लब्ध्वा सा अपि मुमुदे। मोदते इति क्रियापदस्य लिट्लकाररूपं मुमुदे इति। मुमुदे, मुमुदाते, मुमुदिरे इति। अनन्तरं गते पितरि सर्वाणि सन्न्यस्याभरणानि सा जगृहे वल्कलान्येव वस्त्रं काषायमेव च। सापि तत्र वने वासं करोति। अन्ये सर्वेपि सामान्यवस्त्रं वल्कलादिकं यदा धरन्ति तदानीं एषा आभरणानि धरति चेत् सम्यक् न भवति इति सा एव चिन्तितवती। अतः स्वीयानि सर्वाण्यपि आभरणानि सा अपनीय तानि सर्वाणि आभरणानि निष्कास्य कदा गते पितरि गते सति पितुः गमनानन्तरं सर्वाणि आभरणानि सन्न्यस्य सन्न्यस्यति इति क्रियापदं, न्यस्यति इति अस्यति इति क्रियापदं वस्तुतः। सं नि इति उपसर्गद्वयम् अत्र योज्यते, तदानीं सन्न्यस्यति इति भवति। तस्य ल्यवन्तरूपं सन्न्यस्य इत्युक्ते त्यक्त्वा इत्यर्थः। सन्न्यस्यति इत्युक्ते त्यजति इति। सर्वाणि आभरणानि अपनीय जगृहे वल्कलान्येव वस्त्रं काषायमेव च। वल्कलान्येव जगृहे, तथैव काषायं वस्त्रमेव जगृहे गृहीतवती। तत्र गृह्णाति इति यत् क्रियापदमस्ति तस्य आत्मनेपदिरूपं गृह्णीते। गृह्णीते, गृह्णाते, गृह्णते इति एवं रूपाणि स्वीकुर्मः चेत् तस्य लिट्लकाररूपं जगृहे इति भवति। एवञ्च वल्कलान्येव जगृहे, वल्कलान्येव गृहीतवती। तथैव काषायं वस्त्रमेव स्वीकृतवती। इत्युक्ते तत्र अन्ये वनवासिनः ये सन्ति, अन्ये आश्रमवासिनः यथा वस्त्रं धारयन्ति तथैव एषापि वस्त्रं धृतवती। अनन्तरं परिचारैर्गुणैश्चैव प्रश्रयेण दमेन च सर्वकामक्रियाभिश्च सर्वेषां तुष्टिमादते। परिचारैः गुणैश्चैव प्रश्रयेण दमेन च। सा इदानीं सर्वेषामपि सन्तोषं जनितवती। कथं? परिचारैः। परिचारः इत्युक्ते सेवा। तत्र तेषां सेवां कुर्वती सा। तथैव गुणैः, उत्तमगुणैः। प्रश्रयेण, प्रश्रयः इत्युक्ते विनयः। प्रश्रयेण विनयेन, दमेन, दमः इत्युक्ते इन्द्रियनिग्रहः। इन्द्रियनिग्रहेण इत्युक्ते
सा निग्रहमपि करोति स्म, आत्मनिग्रहमपि करोति स्म। एतैः द्वारा सर्वकामक्रियाभिश्च, सर्वकामक्रिया इत्युक्ते तेषाम् इच्छानुसारम्, इत्युक्ते श्वशुरस्य श्वश्रुवाः तथैव पत्युः, तथैव तत्र ये ज्येष्ठाः सन्ति तेषां यथा इच्छा तदनुसारं सा सर्वाण्यपि कार्याणि करोति स्म। एवं कुर्वती सा एवं सर्वकामक्रियाभिः सर्वेषां तुष्टिम् आदधे, तुष्टिं सा जनितवती। आदधे इत्युक्ते अत्र जनितवती इत्यर्थः। तुष्टिः इत्युक्ते सन्तुष्टिः, सन्तृप्तिः। अनन्तरं श्वश्रूं शरीरसत्कारैः सर्वैराच्छादनादितिः, श्वशुरं देवसत्कारैः वाचः संयमनेन च। श्वश्रूं शरीरसत्कारैः सर्वैः आच्छादनादितिः। श्वशुराः इत्युक्ते सत्यवतः मातुः सेवामपि, शरीरसत्कारैः इत्युक्ते शारीरिकसेवा या भवति तादृशीं सेवां करोति स्म। सर्वैः आच्छादनादिभिः, आच्छादनम् इत्युक्ते तत्र वस्त्रम् इत्यर्थः, इत्युक्ते तस्याः वस्त्रधारणम् इत्यादिकं कार्यमपि करोति स्म। श्वशुरं देवसत्कारैः, देवसत्कारः इत्युक्ते तत्र देवपूजादिषु नित्यं देवपूजादिकं सः यत् करोति स्म तत्र तदर्थं यद्यदपेक्षितं तत्सर्वमानीय ददाति स्म, अथवा तत्र साहाय्यं करोति स्म। एतत् कथं करोति स्म? वाचः संयमनेन, सर्वदापि वाचः संयमं सा पालयति स्म। इत्युक्ते अतीव संयमेन सा सम्भाषणं करोति स्म। एवं कुर्वती सा सर्वेषामपि सन्तोषं जनितवती इति। इतोपि श्लोकत्रयमस्ति, वयम् अग्रिमकक्षायां पश्यामः। अत्र सन्देहाः सन्ति चेत् कृपया पृच्छन्तु। एकक्षणं, केवलम् एकक्षणं स्थीयताम्। Okay, so now you all can ask your questions in a minute after Mahodaya comes back. हरि ओम्, क्षम्यताम्। अत्र सन्देहः, प्रश्नाः सन्ति चेत् पृच्छन्तु कृपया। Kannan has a question. अस्तु, ओके। This is a doubt pertaining to the last class. Okay. I sent you in the WhatsApp Ganamurthy Mahodaya. I sent you. Yes. Yes. Actually, I did. The question was, is it Nyasam or Nyasaha? I think it's Nyasaha only. Yes, Nyasaha only. Yes. And two meanings you gave. One is to establish or Sthavanam. Second thing you said was Deha Nyasam, which means Deha Tyagam. So some similar thing you gave today also, Sannyasam. Sannyasam is it. And there are some words like in the Vedam you have that Mahanyasam, Anganyasam, Karanyasam and all that. So what is that? What is the meaning of Nyasam in that context? No, even in that context, the meaning of Nyasa is to place or to put or to keep, This is the meaning everywhere. But when we say Mahanyasaha, we should think तत्र
कस्मिन् सन्दर्भे प्रयोगः क्रियते इति दृष्ट्वा निर्णयः करणीयः इत्युक्ते तस्मिन् सन्दर्भे कश्चन तत्र विशेषार्थः स्यात् विशेषार्थः इत्युक्ते इदानीम् अङ्गन्यासः करन्यासः इत्येतादृशशब्दाः ये सन्ति तत्रापि करन्यासः इत्युक्ते करस्य स्थापनं हस्तस्य स्थापनम् इत्येव स्थापनम् इत्युक्ते कीदृशं तत्र इदानीं मुद्राः भवन्ति मुद्रायां किं भवति इत्युक्ते तत्र तत्र अङ्गुलीनां तत्र विशेषरूपेण स्थापनम् एतदेव भवति खलु तत्र तदेव तत्रापि भवति किन्तु तत्र सर्वत्रापि न्यासः इति शब्दस्य सामान्यार्थः तु स्थापनम् इति देवतायाः स्थापनं महान्यासं लघुन्यासं असत्यं देवतानां स्थापनम् इत्यपि तत्र स्वीकर्तुं शक्यते तत्र इत्युक्ते तत्र अङ्गन्यासः करन्यासः महान्यासः इत्येते सर्वे शब्दाः पारिभाषिकशब्दाः भवन्ति तत्र पारिभाषिकशब्दाः दीस् आर् आल् पारिभाषिकशब्दाः इत्युक्ते टेक्निकल् टर्म्स् अतः तस्मिन् कार्ये कस्मिन् अर्थे प्रयोगः इति तत् पृथगेव द्रष्टव्यं भवति okay and from today's this couple of word meanings which I am not very clear. One is the prathama sloke bhandam is you said it's an or samagri अत्र तु तत्र अनुवादेपि सामग्री इति अर्थः दत्तः इति कारणेन अहं तमेव अर्थं स्वीकृतवान् भाण्डम् इति शब्दस्य वस्तुतः तद् बिग् पाट् इति यदि आङ्ग्लपदं वक्तव्यं चेत् इत्युक्ते महत् पात्रं तत्र पूर्वं तत्र मृत्तिकया निर्मितम् अथवा लोहनिर्मितमपि भवितुम् अर्हति इदानीमपि तत्र ग्रामेषु तत्र स्नानार्थं जलम् उष्णीकर्तुं तत्र तथा भवति भाण्डं तत्र चुल्याः ज्वालनं कृत्वा तत्र जलम् उष्णीकुर्वन्ति भाण्डम् इत्युक्ते तद् बृहत् पात्रम् वस्तुतः भाण्डम् इति तस्मिन् अर्थे प्रयोगः भवति किन्तु अत्र भाण्डम् इति सामग्री इत्यर्थः तत्र अनुवादे दत्तः okay the next one is ritvik which you said it's pratipadikam is ritvij jakarantam yes this and equivalent meanings you said is yaji this somayaji and all that that yaji one yajakah we can say yajakah okay so ritvik is yah yagam karayati saha ritvij is also the meaning is yagam only ritvij the pratipadikam meaning is not yagam the one who does yaga acha okay or the one who performs yaga he is ritvik just like purohita okay then in other rituals we use the word purohita but in yaga for the same person we use the word ritvik एवं हरि ओम Yes. Anyone else who have questions? नमस्ते मम नाम सुमति अस्ति नमस्ते महोदय भवता उक्तं निवत्स्यते इति आर्षप्रयोगः इति कृपया पुनः एकवारं वदति वा सामान्य व्याकरणरीत्या कथं भवति निवत्स्यते इत्यस्य पाणिनीयप्रयोगः भवति निवत्स्यति इति अस्तु इत्युक्ते परस्मैपदीरूपं तावदेव अन्यः कोऽपि भेदः नास्ति अत्र तु आत्मनेपदीप्रयोगः कृतः वस्तुतः परस्मैपदीप्रयोगः पाणिनिसम्मतः इत्युक्ते पाणिनिनियमानुगुणं तथा भवति अस्तु धन्यवादः वसति इति मूलभूतं क्रियापदमस्ति नि इति उपसर्गः अतः निवसति इति भवति तस्य भविष्यत्कालरूपं निवत्स्यति इति
एवमस्ति। अस्तु, अवगम्यते। धन्यवादः। अस्तु। विजया। नमस्ते महोदय। तत्र नमस्ते। 11 श्लोके हा। न मार्हसि इति अस्ति। तत्र अहं तद् वक्तुं विस्मृतवान्। तत्र मा इत्युक्ते माम् इत्यर्थः, न मा अर्हसि इति। अस्तु अस्तु। मा इत्यस्य माम् इत्येव अर्थः। तत्र मां मा आवां नौ अस्मान्नः इति तत्र रूपद्वयं भवति सर्वत्र। अस्मच्छब्दस्य अहम् आवां वयं मां मा आवां नौ अस्मान्नः मया आवाभ्याम् अस्माभिः इत्येवं। तथैव युष्मच्छब्दस्यापि तथैव त्वां त्वा त्वाम् इत्यपि अस्ति, त्वा इत्यपि अस्ति द्वितीयाविभक्तौ। त्वां त्वा युवां वां युष्मान् वः इति। अस्तु महोदय, धन्यवादः। महोदय, 13 श्लोके सपरिच्छदं कन्यां सपरिच्छदं दत्वा इति अस्ति। तत्र सपरिच्छदाम् इति इति किमर्थं नास्ति? तत्र परिच्छद् इति दकारान्तशब्दः सः। यदि आकारान्तशब्दः स्यात् अथवा परिच्छद इति अकारान्तशब्दः स्यात् तर्हि बहुव्रीहिसमासे परिच्छदा इति भवति, आकारान्तत्वं भवति। सपरिच्छद इति आकारान्तं भवति। सपरिच्छदा इति आकारान्तशब्दः चेदेव द्वितीयाविभक्तौ एकवचने सपरिच्छदाम् इति भवति। किन्तु अत्र शब्दः अस्ति परिच्छद् इति, मूलभूतशब्दः परिच्छद् इति दकारान्तशब्दः। तत्र स्त्रीलिङ्गे सपरिच्छदम् इति भवति वा? सत्यं। तत्र हलन्तशब्दः चेत् पुंलिङ्गे स्त्रीलिङ्गे च रूपाणि समानानि भवन्ति। इदानीं परिच्छद् इति दकारान्तशब्दः चेत् अत्र इदानीं समासः अस्ति बहुव्रीहिसमासः, परिच्छदा सहिता। परिच्छदा सहिता अस्ति सा इत्युक्ते अत्र सावित्री। तर्हि सा सपरिच्छद्, सा सपरिच्छदा इति न, सा सपरिच्छद् इत्येव पदं तत्र। अस्तु। इदानीं मरुत् इति शब्दः अस्ति चेत् मरुता सह वर्तते इति समरुत् इत्येव भवति। अथवा स्त्रीलिङ्गशब्दः सरित् इति शब्दः स्वीक्रियते चेत्, अथवा योषित्, योषित् इत्युक्ते महिला इत्यर्थः, योषिता सह विद्यमानः इत्यर्थे स योषित् इत्येव प्रयोगः भवति। तथैव अत्र परिच्छदा सह विद्यमानः सपरिच्छत्, विद्यमाना अपि सपरिच्छत् इत्येव। तस्य द्वितीयाविभक्तौ एकवचने सपरिच्छदम् इति भवति, न तु सपरिच्छदाम् इति। अस्तु, धन्यवादः। Anybody else? I think we are done, Mahodaya. Oh, Jayashri. पञ्चदशश्लोके अर्थः अवगतः। आनाय पदं युत्पत्ति आ प्लस् नीय धातु। आं सत्यं सत्यं लेबन्तं सत्यं। प्रापणे नीन् प्रापणे एव, नीन् प्रापणे इत्येव धातुः। किन्तु तस्य निजन्तरूपं स्वीकरणीयम् अत्र। अतः आनाययति, समानाययति इति क्रियापदं स्वीकरणीयम्। केवलम् आनयति इति क्रियापदं स्वीकृतं चेत् ल्यबन्तरूपम् आनीय इति भवति, अथवा समानयति समानीय इति भवति। अतः अत्र निजन्तमेव स्वीकरणीयं, तदा समानाय्य इति। तत्र एषः विचारः आसीत् खलु, निन्ये समानिन्ये इति किं तत्र पदमासीत्, लिट्लकारः। तत्र तदेकवारं कन्फर्म् कृतं चेत् सम्यक्।
तस्य नीन् प्रापणे इति धातोः लिट्लकारे किं रूपं भवति इति। निन्ये उभयपदी आम् निन्ये इत्येव खलु। अस्तु निनाय परस्मैपदी रूपं निन्ये आत्मनेपदी रूपम्। अस्तु तर्हि तत्र समानिन्ये इति तत्र कर्तरिप्रयोगः किन्तु आत्मनेपदीरूपमस्ति। समानयते इति लट्लकारे रूपं तस्य रूपस्य लिट्लकाररूपं समानिन्ये इति। Kannan, yours is not. Yeah. I think a couple of classes earlier, the padam api, I think I heard it as it is used as a prashna padam. And api has other connotations also, like even, also, such meanings are also. Yes. So which is the more common usage, right? More common is Kimapi. Avadharanam. Actually, api has more than 10 meanings, but mostly used meaning is avadharanam. Avadharanam as well as prashnaha. Both are commonly used. यथा अपि भुक्तम् अपि भोजनं कृतम् इत्युक्ते भोजनं कृतं वा इति। तथैव भोजनम् अपि कृतम् इत्युक्ते अन्यत् कार्यं कृतं तथैव भोजनमपि समाप्तम् इति। भोजनम् आल्सो इति तस्मिन् अर्थे। अर्थद्वयेपि प्रयोगः अस्ति। अन्ये अर्थाः बहवः सन्ति तथा प्रमुखाः न, किन्तु एतौ द्वौ अर्थौ प्रमुखौ। धन्यवादः। एका अपि शङ्का अस्ति। लास्ट् श्लोके 19 प्रश्रयेण विनयेन यस्य प्रश्रयेण श्रय श्रयते श्रयते इति क्रियापदम्। श्रयति श्रयति इत्यपि अस्ति, तद् उभयपदी वा इति न जानामि। श्रयति इत्यपि अस्ति। आम् आश्रयति आश्रयति इति क्रियापदमस्ति खलु, तदेव तत्र। आम् सत्यं, तत्र मूलं क्रियापदमस्ति श्रयति इति। तत्र प्र इति उपसर्गः योज्यते तावदेव। कश्चित् सः प्रश्रयते इत्युक्ते सः विनीतः भवति इति। क्रियापदरूपेणापि वयं प्रयोक्तुं शक्नुमः। सः प्रश्रयते, सः विनीतः भवति। प्रश्रयः इत्युक्ते विनयः इति। धन्यवादः। अस्तु महोदय। अस्तु समापयामः तर्हि। धन्यवादः। अस्तु शान्तिमन्त्रं वदामि। सर्वे भवन्तु सुखिनः,
सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 शुभरात्रिः सर्वेभ्यः शुभरात्रि धन्यवादः महोदय धन्यवादः सर्वे सर्वेभ्यः